सर्वेभ्यो नमो नमः। न जातिवादः न च क्षेत्रवादः भवतु हि सर्वोपरि राष्ट्रवादः भवतु हि सर्वोपरि राष्ट्रवादः न धर्मवादः न च धर्मवादः हृदयेषु भवतु भवमानवादः हृदयेषु भवतु भवमानवादः न देशद्रोहः विद्रोहवादः न च भवतु मनसि विस्फोटवादः न च भवतु मनसि विस्फोटवादः न भव शान्त पापं पापं च शान्तं शान्तश्च भवतु आतङ्कवादः शान्तश्च भवतु आतङ्कवादः न कर्मवादः न कुकर्मवादः न कर्मवादः न कुकर्मवादः भवतु च पुत्रापि न भ्रष्टवादः भवतु च पुत्रापि न भ्रष्टवादः भव कर्मनिष्ठः कर्तव्यनिष्ठः लसतु हि सर्वत्र सुकर्मवादः लसतु हि सर्वत्र सुकर्मवादः न द्वेषवादः न प्रपञ्चवादः न द्वेषवादः न प्रपञ्चवादः तिष्ठतु च पुत्रापि न शत्रुवादः तिष्ठतु च पुत्रापि शत्रुवादः भवतु च वसुधैव कुटुम्बवादः विश्वे च वरधतु इह विश्ववादः विश्वे च वरधत् इह विश्ववादः न भेदभावः न विभेदवादः न शैववादः न च शाक्तवादः न खण्डवादः न च द्वैतवादः भवतु च वरधत्वद्वैतवादः भवतु च वरधत्वद्वैतवादः न वर्णवादः न च लिङ्गवादः न वर्णवादः न च लिङ्गवादः न भासवादः न च भूसवादः जगति च तिष्ठतु खल्वैकवादः भूमो च प्रसरतु विश्वैकवादः भूमो च प्रसरतु विश्वैकवादः गेहे च ग्रामे राज्ये च राष्ट्रे गेहे च ग्रामे राज्ये च राष्ट्रे विश्वे च प्रवहतु इह शान्तिवादः विश्वे च प्रवहतु इह शान्तिवादः भुवनेऽस्मिन् लोके कल्याणवादः भुवनेऽस्मिन् लोके कल्याणवादः विलसतु हि सर्वत्र स्नेहवादः विलसतु हि सर्वत्र स्नेहवादः हे राष्ट्रवादः हे मानवादः हे कर्मवादः कर्तव्यवादः हे कर्मवादः कर्तव्यवादः समभाव भवतु समवाद वदतु हे शान्तिवादः हे कुटुम्बवादः हे शान्तिवादः हे कुटुम्बवादः हे शान्तिवादः हे कुटुम्बवादः धन्यवादः।